इदानीं गणेशस्य माहात्म्यवर्णनम् ईषदेव प्रस्तौमि। सिन्धूरारुणवर्णवर्णिततनुं भ्राजद्हिरण्याङ्गदं गौरीनन्दनसुन्दराकृतिममुं तुङ्गान्तरङ्गायितं वन्दे वन्द्यपदं सुतापसवरैर्यस्याङ्घ्रिबालातबध्यानाद्यातिसहस्रधा विघटिता विघ्नान्धकारावली। गणेशः सिन्धूर अरुणवर्णवर्णिततनुः पुनः अरुणवर्णयुक्त सुवर्णहारी अस्ति। तदर्थं सूर्यः एव प्रदृश्यते। यथा सूर्यः सूर्योदयेन विघ्नान्धकारावली नष्टा भवति, तथा गणेशोदयेन अस्माकं मनसः अंधकारमपि नश्यतु इति अस्य श्लोकस्य अभिप्रायः। कमलानि सूर्यकिरणैस्तरुणैरपयातनिद्रमुदयं व्यगमन् हृदयानि पद्मसदृशानि शुभदृष्टितोऽभ्युदयमभ्यगमन्। यथा सूर्योदयेन निद्रितपदानि कमलानि अनिद्रितपदानि भवन्ति, तथा गणेशोदयेन अस्माकं हृदयानि निद्रितपदानि आसन्, तथा गणेशोदयेन इदानीं विकसितानि सञ्जातानि। वन्दे विनायकं भक्तामोददं मोदकप्रियं धारणे सर्वविघ्नानां विभ्राजित्सायकोपमम्। विनायकः सायकोपमः सन्दृश्यते। कथमित्युक्ते सर्वविघ्नानां सायकोपमः अस्ति। भक्तानां विघ्ननाशकः अस्ति। इति तवनुतिमेताम् एकदन्तप्रगाथां त्रितयकवनयुक्तां बालवाचा प्रणीतां शुभकरहरपापं स्वीकुरुस्वानुकम्पं जय जय करुणाब्धे श्रीगणेश प्रसीद। मदीयां सदोषां कलभाषणं गणेशाय अर्पयामि इत्युक्त्वा मम वाग्व्यापारात् विरमामि। श्रीकृष्णार्पणमस्तु। 10 वयस्कः।